हरि ओम श्री गुरुभ्यो नमः। हरि ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै वर्णं यतेन्द्रं प्रणवं वन्दे मजामातरामहिं लक्ष्मीनाथं समारम्भं नादयामदामध्यमाम् अस्मदाचार्यपर्यन्तं गुरुशेखरो योगिवाहान् भक्ताङ्गेरेण वरदानाय चन्द्रमिश्रान् श्रीमत्पराङ्गुजामणिं प्रणतोऽस्मि गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय वामनाय नमः श्रीधराय ऋषिकेशाय नमः दामोदराय नमः उपेन्द्राय नमार्ये नमः श्रीकृष्णाय नमः दीपद्धोते नमोऽस्तुते रात्रिकालाञ्चं दीपं प्रज्वल्य दीपान्ते प्रणम्याः नत्रं देवताध्वारं लाञ्छनं घण्टावरां कृत्वं परब्रह्मार्षि परमात्मा देवता देवी गायत्रीं सर्वोदोषं शुक्लां भरधरं विष्णुं जयवर्णं चतुर्भुजं वन्दये दिव्याकारं सरोजाक्षं शङ्खचक्रगदाधरं सुगन्धद्वाराञ्जनयं विश्वक्सेनं नमाश्रये यस्यं वरदवक्ताभ्यां मृषाभ्यां मृषतं विघ्नं विघ्नं सततं विश्वक्सेनं नमाश्रये वरं विद्यावरं दैववरं तदेवः लक्ष्मीपते निर्विघ्नस्वरामे यत्र योगेश्वरं कृष्णो यत्र भातो धनुर्धरः तत्र श्रीविजयसकलामकल्याणभाजनं यत्र जायते पुरुषं दमजं नित्यं शरणं हरिं सर्वदां सर्वकार्येषु नास्ति तेषां मङ्गलः मङ्गलाय तेन हरे लाभस्तेषं जयस्तेषं गतस्तेषं पराभव येषा बिन्दवरश्चामोदयास्तो जनार्दन आपदं श्रीरामं भूय भूया नमाम्यहम् ॐ श्री लक्ष्मीनारायणाभ्या नमः ॐ श्री सीतारामाभ्या नमः ॐ श्री भूलीला लक्ष्मीवराह वेङ्कटेश्वरस्वामिने नमः ॐ उमामहेश्वराय नमः ॐ पार्वती परमेश्वराय नमः ॐ दुर्गागणापतये नमः ॐ अनन्तदेवशिष्टाभ्या नमः ॐ क्षेत्रमालकाय नमः ॐ पार्वती परमेश्वराय नमः ॐ इन्द्रादिक्पालकदेवताभ्या नमः ॐ आदित्यादिनवग्रहदेवताभ्या नमः ॐ मध्यलोकपालकदेवताभ्या नमः सर्वेभ्यो श्रेष्ठवेभ्यो महाभागवताभ्यो नमः पंचपालदेवताभ्यो नमः योगदेवादेवताभ्यः कल्पे वैवस्वतः मन्वन्तरे कलियुगे प्रथमपादे जन्मोद्भेदे भरतवर्षे भरतखण्डे वेददक्षिणविभागे कृष्णाकावेरी मध्यप्रदेशे श्रीवेङ्कटाचलशेषाचलप्रदेशे श्रीभक्तिनाथग्रामे प्रभवादे दृष्टिसंवत्सरामध्ये श्रीवराभवरामसंवत्सरामासे कृष्णपक्षे गौरं शुभादिनो देवोत्तमस्य देवतां सार्वभौमस्य श्रीमदखिलाण्डकोटे ब्रह्माण्डनायकस्य देवदेवस्य संकल्पितः तृतीयदिवसः रात्रिकालाञ्चः भर्गो देवस्य देवहे दिव्यवरप्रचोदयात् एवं गणविशेषेण विशिष्टायां अस्यां शुभदस्मारहं गोत्राणहं नामदेस्याः असीमनामस्य कल्वानामस्य रोजियानामस्य सरानामस्य भगवद्गीतानामस्य आर्यानामस्य सकुटुम्बस्वान् गोत्रानामस्य वेदानामस्य आर्यनामस्य माहीनामस्य अंबानामस्य हिंसानामस्य कविनामिनाम्यः सदाविनामस्य औदरामस्य कुटुंबस्य समानमस्य सजमाना बेर्चिप्पै शहीबनामस्य कलिमानाम्यः वजीरनामस्य सकुटुंबसमानमस्य ఆరు చెప్పిండేవాళ్ళు చెప్పొద్దండి దండం పెట్టుకుని చెప్పుకునేవాళ్ళు చెప్పండి ఫాజిల్నాం దిశ చరిష్మానామ్యహం शाहरुखनाम दिशा विहारनाम्यः सविजलनामस्य समीरनाम्य सुभाषनामस्य
योजनादिस्य सकुटुम्बस्य समानस्य वाक्यमध्यर्थं दिने दिने व्यापारविरुद्ध्यर्थं पुत्रपौत्राविरुद्ध्यर्थं धर्मार्थकामोक्षितविधा बलपुरुषार्थसिद्ध्यर्थं इष्टकामार्थफलसिद्ध्यर्थं विद्याबुद्धिउद्योगं प्राप्तिफलसिद्ध्यर्थं प्रमोशनमाप्तिफलसिद्ध्यर्थं सकलाधनकनकवस्तुवाहनफलसिद्ध्यर्थं लक्ष्मीकटाक्षफलसिद्ध्यर्थं सम्पूर्ण आयुरारोग्यैश्वर्यफलसिद्ध्यर्थं श्री नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः वसूधनाय नमः त्रिविक्रमाय नमः वामनाय नमः विभूते नमः सुरभिये नमः परमात्मिकाय नमः वाजे नमः पद्मालयाय नमः पद्माय नमः तुतिये नमः स्वाहाय नमः स्वदाय नमः सुदाय नमः धन्याय नमः हिरण्याय नमः लक्ष्मीये नमः नित्यविष्णाय नमः विभावनाय नमः आदित्याय नमः दीप्त्याय नमः दीप्ताय नमः वसुदाय नमः वसुदाय नमः कमलाय नमः कान्ताय नमः कामाख्याय नमः कमलासंभवाय नमः अनुकृताय नमः बुद्धे नमः हरिगाय नमः हरिवल्लभाय नमः अजोगाय नमः अमृताय नमः दीप्ताय नमः लोकलोकविनाशनाय नमः धर्मलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः देवे नमः पद्मिने नमः पद्मिगन्धरे नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसादवके नमः प्रभाय नमः चन्द्रवदनाय नमः चन्द्राय नमः चन्द्रसौन्द्रे नमः नागरे नमः गत्याय नमः विमलाय नमः विश्वने नमः कृष्णे नमः दारिद्र्यनाशने नमः वेदवस्करणे नमः शान्ताय नमः शुक्रवाल्याम्बराय नमः श्रियाय नमः भास्कराय नमः विद्वालयाय नमः वरारोहाय नमः हेरत्ने नमः वसुन्धराय नमः उदाराङ्गाय नमः हरिणे नमः हेममान्ये नमः धनधान्यागरे नमः सिद्धये नमः सौम्याय नमः सुमेशनन्दनाय नमः वरलक्ष्मे नमः वसुप्रदाय नमः शिवाय नमः हिरण्यवरागाय नमः समुद्रातनयाय नमः देवे नमः सर्वोपरिवारे नमः नवदुर्गाय नमः महाकालिये नमः ब्रह्मा विष्णु शिवात्मिकाय नमः त्रिकाल ज्ञानसम्पन्नाय नमः ओम श्री भुवनेश्वराय नमः श्री द्रौपदी मातदेवताभ्यो नमः अष्टोत्तरं पूजां समर्पयामि केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णुवे नमः वसूधनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकराभ्यो नमः अष्टोत्तरं एकदावः पूजां समर्पयामि प्रत्यक्षदेव दर्शयामि हरिद्रा कुङ्कुमाचूर्णं समर्पयामि पुष्पाणि समर्पयामि धूपमाभ्रार्घयामि दत्तमंगलां देवं हिरण्यमात्रावतं मौर्णां ददादेकं दानेकं ब्राह्मणोपाहारते एकदेव जमानोहाय तेजोहुर्वाहाते द्रौपदी मातदेवताभ्यो नमः तत्पूरः एकार्तिकदीपं दर्शयामि धूपदीपान्तरः आचमनीयां समर्पयामि
मध्ये मध्ये पानीयं दर्शयामि हस्तप्रेक्षणपादिराजनोत्तराः नीराजनं दर्शयामि మాలేసుకుని రండి సరే ఇంకో రోజు అన్నదానం కాల్ చేస్తున్నాను. తినేసినాలు ప్లేట్లు గ్లాసులు మీరు ఈ గ్లాసులు ఎత్తేయండి మా యాక్టర్ పడేస్తున్నటువంటి గ్లాసులు దయచేసి గ్లాసులు కూడా ఎత్తేయాల तत्त्वेवाणे भुवाशं यः पार्थिभाने विवस्त्राजागौनियो अन्नपायदतरगं सदन्नं विचक्रमाणप्रमगः विष्णोरराटभसे विष्णोरुष्ट्रभसे विष्णवेस्तो विष्णुसूरसे विष्णो ध्रुवमसे वैष्णवसे विष्णवे त्वाः तरस्य प्रियामुखे धातो हास्यम् नरो यन्त्रद्धेपयाभो वदन्ते उरुक्रमस्य नाम हे बन्धुरित्या अधिक्षयन्ते भुवनानि विश्वाः परोमत्तयां धनमवैदानां ते महात्मवदहन्ते उभेदे विद्यरजरे पृथिव्य विष्णो देवत्वं नरमस्य विश्वे विष्णुर्मानुषे दर्शन् ध्रुवानो हन्यक्षीरया जनानः पूर्वगेतश्च निजमाचारः त्रिदेशा भूते वेद एकाहं विचक्रमे चक्रं महित्वा प्रवष्टुष्टं तव हर्षदं देशकम् अस्य प्रदेवस्य